आलस्यं हि मनुष्याणाम् आलस्यं हि मनुष्याणाम् आलस्यं हि मनुष्याणाम् आलस्यं हि मनुष्याणाम् शरीरस्थो महान् रिपुः शरीरस्थो महान् रिपुः शरीरस्थो महान् रिपुः शरीरस्थो महान् रिपुः नास्त्युद्यं समो बन्धुः नास्त्युद्यं समो नास्त्युद्यं समो बन्धुः नास्त्युद्यं समो बन्धुः कृत्वायं नावसीदति कृत्वायं नावसीदति कृत्वायं नावसीदति कृत्वायं नावसीदति स्वः कार्यम् अद्य कुर्वीत् स्वकार्यमद्य कुर्वीत् स्वः कार्यम् अद्य कुर्वीत् स्वकार्यमद्य कुर्वीत् पूर्वाण्ये च प्रहाणिकम् पूर्वाणे च प्राणिकम् पूर्वाण्ये च प्रहाणिकम् पूर्वाणे च प्राणिकम् न हि प्रतीक्षते मृत्युः न हि प्रतीक्षते मृत्युः न हि प्रतीक्षते मृत्युः न हि प्रतीक्षते मृत्युः कृतमस्य न वा कृतम् निगमस्य न वा कृतम् सत्यं ब्रूयात् प्रियं ब्रूयात् सत्यं ब्रूयात् प्रियं ब्रूयात् सत्यं ब्रूयात् प्रियं ब्रूयात् सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यं प्रियं न ब्रूयात् सत्यं प्रियं न ब्रूयात् सत्यं प्रियं न ब्रूयात् सत्यं प्रियं प्रियं च नानृतं ब्रूयात् प्रियं च नानृतं ब्रूयात् प्रियं च नानृतं ब्रूयात् प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः एष धर्मः सनातनः एष धर्मः सनातनः एष धर्मः सनातनः